ನಮಸ್ತೆ ಇವತ್ತು ಭಗವದ್ಗೀತೆಯ ಮೊದಲ ಅಧ್ಯಾಯದ ಹದಿನೈದು ಶ್ಲೋಕಗಳನ್ನು ಒಟ್ಟಿಗೆ ಹೇಗೆ ಹೇಳುದು ಅಂತ ನೋಡುವ ಮೊದಲಿಗೆ ಅಥ ಅರ್ಜುನ ವಿಷಾದ ಯೋಗ ಅಂತ ಹೇಳಬೇಕು ಈಗ ಶ್ಲೋಕಗಳು ಅಥ ಪ್ರಥಮ ಅರ್ಜುನ ವಿಷಾದ ಯೋಗ ಧೃತರಾಷ್ಟ್ರ धर्मक्षेत्रे कुरुक्षेत्रे युयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जया सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं योढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजावचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूम् गूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरामहेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकिता नः काशिराजश्च वीर्यवान् कुरुचित्कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रोद्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टा एतान्निबोधद्विजोत्तमा नायका मम सैन्यस्य सञ्ज्ञार्थं तान्द्रवीमिते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामाविकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् भी पर्याप्तं त्विदमेतेषाम् तेषां बलं भीमाभिरक्षितम् भी अयनेषु च सर्वेषु यथाभागमवस्थिताः भीष्ममेवाभिरक्षन्तो भवन्तः सर्व एव हि तस्य सञ्चनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दध्मौ प्रतापवान् ततः शङ्खाश्च भेर्यश्च पणवानकगोमुखाः सहसैवाभ्य हन्यन्तसशब्दस्तु मुलोऽभवत् ततश्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः ಪಾಂಚಜನ್ಯ ಋಷಿಕೇಶೋ ದೇವದತ್ತಂ ಧನಂಜಯಃ ಪೌಂಡ್ರಂ ದೋ ಮಹಾಶಂಖಂ ವೃಕೋದರಃ ಇವತ್ತಿಗೆ ಒಟ್ಟು ಹದಿನೈದು ಶ್ಲೋಕಗಳನ್ನು ಒಟ್ಟಿಗೆ ಹೇಗೆ ಕಲಿಯುವುದು ಅಂತ ಹೇಳಿ ಆಯ್ತಲ್ವಾ ಹಾಗಾದ್ರೆ ಮುಂದಿನ ಸರಿ ಇನ್ನೊಂದು ಶ್ಲೋಕದ ಒಟ್ಟಿಗೆ ಬರ್ತೇನೆ ಧನ್ಯವಾದಗಳು